हाथ ना डाल भाई तू। हां विश्राम दिवसे ओम भवम देवम कर्मयामि सर्वम देवम कर्मयामि सानम देवम कर्मयामि पशुपतिं देवम कर्मयामि गोकुलं देवम कर्मयामि रुद्रं देवम कर्मयामि भीमं देवम कर्मयामि महान्तं देवम कर्मयामि भवस्य देवस्य पत्नी कर्मयामि ओम सर्वस्य देवस्य पत्नी कर्मयामि ओम ईशानस्य देवस्य पत्नी कर्मयामि ओम सर्वस्य देवस्य पत्नी कर्मयामि ओम पशुपतिं देवस्य पत्नी कर्मयामि उग्रस्य देवस्य पत्नी विशेष।